दशमस्कन्धः अतेकोनषष्टितमोऽध्यायः 59th chapter रागं मध्यमावती राजोवाच यदा हतो भगवता भौमे येन च ता स्त्रियः निरुद्धाये तदा चक्ष्व विक्रमं शार्ङ्गधन्वनः श्रीशुक उवाच इन्द्रेण हृतक्षत्रेण हृतकुण्डलबन्धुना हृतामराद्रिस्थानेन ज्ञापितो भौमचेष्टितम् स भार्यो गरुडारूढः प्राच्योतिशपुरं ययो गिरिदुर्गैः शस्त्रदुर्गैः जलाग्नि अनिलदुर्गमम् मुरपाशायुतैर्घोरैः दृढैः सर्वत आवृतम् गदया निर्विभेदाद्रीन् शस्त्रदुर्गानि सायकैः चक्रेणाग्निं जलं वायुं मुरपाशान् तथासिना शङ्खनादेन यन्त्राणि हृदयानि मनस्विनाम् प्राकारं गदया गुर्व्या निर्विभेदगदाधरः पाञ्चजन्यध्वनिं श्रुत्वा युगान्ताशनिभीषणम् मुरश्रयान उत्तस्थौ दैत्यः पञ्चशिराजलात् त्रिशूलमुद्यम्य सुदुर्निरीक्षणो युगान्तसूर्यानलरोचिरुल्बणः रसत्स्त्रिलोकीमिव पञ्चभिर्मुखैः अभ्यद्रवत्तार्क्षसुतं यथोरगः आविद्यशूलं दरसागरुत्पदे निरस्य वक्त्रैः व्यनदत्स पञ्चभिः सरोदसी सर्वदिशोऽन्तरं महान् आपूरयन्नण्डकटाहमावृणोत् तदा पदद्वै त्रिशिखं गरुत्पदे हरिशराभ्याम् अभिनत्रिदौजसा मुखेषु तं चापि हरैः शरैरताडयत् तस्मै गदां सोऽपिरुषा व्यमुञ्चत तामापतन्तीं गदया गदामृदे गदाग्रजो निर्विविधे सहस्रधा उद्यम्य बाहूनभिधावतोजितः शिरांसि चक्रेण जहार लीलया यसुः पपातामसि कृत्तशीर्षो निकृत्तशिङ्गो शृङ्गोऽद्रिरिवेन्द्र तेजसा तस्यात्मजा सप्तपितुर्वदातुराः प्रतिक्रियामर्षजुष समुद्यताः ताम्रोऽन्तरिक्षश्रवणो विभावसुः वसुर्नभस्वान् अरुणश्च सप्तमः पीठं पुरस्कृत्य च मूपतिं मृदे भौमः प्रयुक्ता निरगन् ऋतायुधाः प्रायुञ्जतास्ताद्य शरानसीन् गदाः शक्तिरिष्टिशूलानि अजिते ऋषोल्बणाः तच्छत्रकूटं भगवान् स्वमार्गणैः अमोघ वीर्यः तिलशः चकर्तः तान् पीठमुख्याननयत्यमक्षयम् निकृत्त शीर्षोर्भुजाङ्घ्रिवर्मणः स्वानीकपान् अच्युत चक्र सायकैः तथा निरस्ता नरकोधरासुतः निरीक्ष दुर्मर्शन अस्त्रवन्मदैः गजैः पयोधि प्रभवैः निराक्रमत् दृष्ट्वा सभार्यं गरुडोपरि स्थितं सूर्योपरिष्टात् सतडिद्घणं यथा कृष्णं स तस्मै यस्सृजच्छतग्निं योधाश्च सर्वे युगपत्स्पविव्यदुः तद्भौमसैन्यं भगवान् गदाग्रजो विचित्रवाजैः निशितैः शिलीमुखैः निकृत्त बाहूरुशिरोग्रविग्रहम् चकारतर्ह्येव हताश्वकुञ्चरम् यानि योधैः प्रयुक्तानि शस्त्रास्त्राणि कुरुद्वः हरिस्तानि अच्छिनत्तीक्ष्णैः शरैरेकैकशस्त्रिभिः मुह्यमान सुपर्णेन पक्षाभ्यां निघ्नता गजान् गरुत्पदान्यमानाः तुण्डपक्षनखैर्गजाः पुरमेवाविशन्नार्ता नरको युध्यत दृष्ट्वा विद्रावितं सैन्यं गरुडेनार्तितं स्वकम् तं भौमः प्राहरच्छक्त्या वज्रप्रतिगतो यतः नाकम्पततया विद्धो बालाहतैव द्विपः शूलं भौमोर्चितं हन्तुम् आददे विततोद्यमः तद्विसर्गात् पूर्वमेव नरकस्य शिरो हरिः अपाहरद्गजस्तस्य चक्रेण क्षुरनेमिना सकुण्डलं चारु किरीटभूषणं बभूव पृथिव्यां पतितं समुज्ज्वलत् आहा इति साद्विति ऋषयः सुरेश्वरा माल्यैः मुकुन्दं विकरन्त ईडिरे ततश्च भूकृष्णमुपेत्य कुण्डले प्रतप्तजाम्बूनगरत्तभास्वरे सवैजयन्त्या वनमालया प्राचेतसम्
प्राचेतसं छत्रमतो महामणिम् अस्तौषीत् अथ विश्वेशं देवी देववरार्चितम् प्राञ्जलिः प्रणता राजन् भक्तिप्रवणया धिया भूमिरुवाच देवदेवेश नमस्ते देवदेवेश शङ्खचक्रगदाधरा भक्त उच्चोपातरूपाय भक्तेच्छोपातरूपाय परमात्मन् नमोऽस्तु ते नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजाग्रगे नमो भगवते तुभ्यं वासुदेवाय विष्णवे पुरुषाय आदिबीजाय पूर्णबोधाय ते नमः देवदेवेशाय नमः शङ्खचक्रगदाधराय नमः भक्ताय नमः उच्चोपातरूपाय नमः परात्माय नमः ते नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमः पंकजाग्रये नमः भगवते नमः तुभ्यं नमः वासुदेवाय नमः विष्णवे ते नमः पुरुषाय आदिबीजाय नमः पूर्णबोधाय नमः जाय नमः जनयित्रे नमः ब्रह्मणे नमः अनन्तशक्तये नमः परावरात्मने नमः भूतात्मने नमः परमात्मने नमः ते नमः त्वं वै शिक्षुरज उत्कटं प्रभो तमो निरोधाय विभर्ष्य समृद्धः स्थानाय सत्त्वं जगतो जगत्पदे कालप्रदानं पुरुषो भवान् परः अहं पयो ज्योतिरथानिलो नभो मात्राणि देवा मन इन्द्रियाणि कर्ता महानित्यखिलं चराचरं त्वयि अद्वितीये भगवन्नयं भ्रमः तस्यात्मजोऽयं तव पादपङ्कजं भीतप्रपन्नार्तिहरोपसादितः तत्पालयैनं कुरु हस्तपङ्कजं शिरस्य मुष्या किल कल्मषापहं श्रीशुक उवाच इति भूम्यार्तितो वाग्भिः भगवान् भक्तिनम्रया दत्वा भयं भौमगृहं प्राविशत् सकलर्धिमत् तत्र राजन्यकन्यानां षट्सहस्राधिकायुतम् भौमाहृदाना विक्रम्य राजभ्यो ददृशे हरिः तं प्रविष्टं स्त्रियो वीक्ष्य नरवीरं विमोहिताः मनसा बभ्रिरे अभीष्टं पतिं दैवोपसादितं भूयात् पतिलयं मह्यं धाता तद् अनुमोदता इति सर्वाः पृथक् पृष्टे भावेन हृदयं दधुः ताप्राहिणो द्वारवतीं सुभृष्टविरजोऽम्बराय नरयानैन् महाकोशान् रथाश्वान् रविनं महत् ऐरावतकुलाभांश्च चतुर्दन्तान्तरस्विनः पाण्डुरांश्च चतुष्षष्टिं प्रेषयामास केशवः गत्वा सुरेन्द्र भवनं दत्त्वा आदित्यै च कुण्डले पूजितः त्रिदशेन्द्रेण सहेन्द्रान्या च सप्रियः चोदितो भार्ययोत्पाट्य पारिजातं गरुत्मति आरोप्य सैन्द्रान् विबुधान् निर्जित्योपानयत्पुरम् स्थापितः सत्यभामाया गृह उद्यान उपशोभणः अन्वगुर्भ्रमरा स्वर्गात् तद्गन्धा प्रबलम्पटाः या च आनम्य किरीटकोटिभिः पादौ स्पृशन् अच्युतमर्थसाधनम् सिद्धार्थये तेन विगृह्यते महान् अहो सुराणां च तमो निगाढ्यताम् अथो मुहूर्त एकस्मिन् नानागारेषु तास्त्रियः यतो पये मे भगवान् तावद्रूपधरो व्ययः गृहेषु तासामनपायतर्क्यकृत निरस्तसाम्यातिशयेषु अवस्थितः रेमे रमाभिर्निज कामसम्प्लुतो यथेतरो गार्हकमेधिकां शरण् इत्थं रमापतिम् अवाप्य पतिं स्त्रियत्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीया भेजुर्मुदा विरतमेदितयानुरागहासावलोकनवसङ्गम जल्पलज्जाः प्रत्युद्गमासन वरार्गण पाद शौचताम्बूल विश्रमणवीजन गन्धमाल्ये केश प्रसार शयन सपनोपहार्हैः दासी शता अपि विभोः
विदधु स्मदार्त्यम्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पारिजातहरण नरकवधो नाम एकोनषष्टितमोऽध्यायः। श्री अरगे नमः, श्री अरगे नमः, श्री अरगे नमः। गोपिका जीवन स्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।